शान्ताकारं भुजल पद्मनाभं सुरेशं विश्वाधारं गगन सदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनं योगि हृध्यानगम्यम् वन्दे विष्णुं भव भयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकंशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीका विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्त भूतानामादिभूताय भूभृते अनेक रूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीट कुण्डलं सपीत वस्त्रं सरसि रुभेक्षणम् सहार वक्षस्थलशोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोपरि i